Namaste everyone. Harda Swagatam. Let us start with Guru Vandanam. गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो. ध्यानम्. सिन्दूरारुणविग्रहान् त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहाम् पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्. अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम्. ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम्. सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसिते क्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्य भूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिका. श्रीमात्रे नमः. श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता. उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला. मनोरूपेक्षुकोदण्ड पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्ड मण्डला. Today I might not be able to teach any new verses or explain the meanings as I have a very bad cold and throat issue. So what we will do is Kshamyatam for the inconvenience. So what we will do is we will do a quick revision of the verses what we learnt in the last two classes, that is 151 to 160, and then I request the attendees to practice chanting with the help of the very talented panelists. So I'll directly go to verse number 151. Ishu and Trayi, you can chant 150 to 160, 151 to 161, 160th verse, and then please call out the names of the attendees and for chanting practice. Please go ahead. I will be here, but I request the panelists to take the lead. Yeah, you can start. Try. सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामधुक् कामरूपिणी। कलानिधिः काव्यकला रसज्ञा रससेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परञ्ज्योतिः परं धाम परमाणुः परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। One second Praneshwari. issue. I guess we had stopped till 155, right? Correct me if I'm wrong. Was it till 150? Yeah, I think we had stopped at 155. So we can start with the attendee practice. Ramaswamy Mahodaya, I have unmuted you. कालरात्र्यादिशक्त्यौ गौहृदा स्निग्धौदनप्रिया महावीरेन्द्रवरदा राहिण्यम्बा स्वरूपिणी। Ramaswamy Mahodaya, if you do not mind, can you please chant again? It was not clear for me. कालरात्र्यादिशक्त्यौ गौहृदा स्निग्धौदनप्रिया महावीरेन्द्रवरदा रागिण्यम्बा स्वरूपिणी। Mahodaya, it is Kalaratradi Shaktyaubhavrita and Snigdhaudanapriya as a Mahaprana. Can you repeat? Okay. कालरात्र्यादिशक्त्यौ गौहृदा स्निग्धौदनप्रिया महावीरेन्द्रवरदा रागिण्यम्बा स्वरूपिणी। There's no stress on the Vrita. It is just Shaktyaughavrita. Okay. Okay. धन्यवादः महोदय। कालरात्र्यादिशक्त्यौ गौहृदा स्निग्धौदनप्रिया। I shall practice. Okay. धन्यवादः महोदय। धन्यवादः। P. Nalini Jayanti. Nalini Bhagini. Oh. Ram Ram Ram. Mani मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता ढामर्यादिभिरावृता। Could you repeat the last pada, Bhagini? Damaryadibhiravrita. ढामर्यादिभिरावृता। धन्यवादः भगिनी। सुब्रह्मण्यं कृष्णन् महोदय। राम राम राम। रक्तवर्णा राम। गुणां न प्रीतमानसा समस्तभक्तसुखदा लाकिण्यम्बा स्वरूपिणी। उत्तमं महोदय, धन्यवादाः। ध्रुवाचरण सिंह महोदय। ध्रुवाचरण सिंह महोदय। Ram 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 Bhagini. Ram Ram Ram. Could you chant the 104 verse, please? Okay, ma'am. स्वाधिष्ठानाम्बु जगता चतुर्वक्त्र मनोहरा शूलाध्यायोघ संपन्ना पीतबन्नातिगर्भिता। Mahodaya, listen to me carefully and then chant it again, okay? स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता। Could you chant it, Mahodaya? स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाध्यायुगसम्पन्ना पीतवर्णातिगर्भिता। उत्तमं महोदय, धन्यवादाः। धन्यवादः। धन्यवादः। श्रीविद्या भगिनी। मेदोनिष्ठा मदो मदो मेदोनिष्ठा मदो प्रीता बन्दिन्यादिसमन्विता दद्यनासक्तहृदया काकिनी रूपधारिणी। Bhagini, can you try chanting with the Mahapranas again? Yeah. मेदोनिष्ठा मदो प्रीता One second, बन्दी। Bhagini. Kshamyatam, one second. You have to give a little more stress on the highlighted words, highlighted letters. Do you want me Okay. to chant it for you once? No, I will stress, madam. Ha. I मेदोनिष्ठा मधु प्रीता बन्दिन्यादिसमन्विता दध्यनासक्तहृदया काकिनी रूपधारिणी। धन्यवादः भगिनी। उत्तमम्। Thank you. Doctor Malini P भगिनी। नमस्ते। नमस्ते भगिनी, राम राम राम। राम राम राम। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता। Bhagini, could you chant the second pada again? Panchavaktrasti samsthita. पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता। It is Panchavaktrasthi samsthita. Both the sthi are Mahapranas. Can you repeat again? Okay. Yeah, sure. Panchavaktrasti samsthita. A little more stress on both the stha, Bhagini. Okay. Panchavaktrasti samsthita. Very good. Dhanyavadaha. Dhanyavada. Dhanyavadaha. Vandana Bhagini. Ram Ram Ram. Ram Ram Ram. मुग्धोदनासक्तचिता साकिन्याम्बास्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। It is Mudgaudana Sakta Chitta. Can you repeat the line, Bhagini? मुद्गोदनासक्तचिता साकिन्या Mudgauda. One second. Mudgaudana. मुग्धोदना No. Mudgaudana. Mudgaudana. मुद्गोदना Ha. सक्तचिता। Okay, thank Sakta Chitta. The has a, you have to okay. the Chitta. You have to give a little more stress on the. It is a dvitva. Okay. Can you repeat? मुद्गोदना सक्तचित्ता। Yes, Bhagini. Very good. Okay, thank you Dhanyavadaha. so much. Shri Ram Mahodaya. Ram Ram Ram. Ram Ram. Ram Ram Ram. मज्जा संस्थाहं सवीति मुख्यशक्ति समन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी। Could you repeat the second pada, Mahodaya? Hamsavati. Hamsavati मुख्य शक्ति समन्विता। धन्यवादः महोदय। उत्तमं। राम राम राम। अनु वेङ्कटरामन् भगिनी। राम राम राम। राम राम राम। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। उत्तमं भगिनी। धन्यवादाः। राम राम राम। शिवकामी राधाकृष्ण भगिनी। सर्वोदन प्रीतचित्ना याकिनी अम्बा स्वरूपिणी स्वाहा स्वादा स्वदा Maita. I'm not able to say that. Oh, one second. Shall I chant it once? Yeah, please. Sarvodana Prita Chitta Yakinyamba Swarupini Swaha Swadha Matirmedha Shruti Smritiраnuttama. Okay. Sarvodana Prida Chitta Yakini Amba Swarupini Swaha Swada Swada Madirmeda Shri Tiri Shruti Smritir Anuttama Shruti Smritiраnuttama. Shrutis, say it again. Shrutis Shruti Smritiраnuttama. Shrutis Smitira Anuttama. Ha. Shruti Smritiраnuttama. Shrutis Smritiраnuttama. Shrutis Mitira Anuttama. Ha. Shrutismritiranuttama. Shrutismitra Anuttama. Sorry. That's fine. It's okay. उत्तमं धन्यवादाः। चिवुकुला श्रीवाहिनी वान्हि वाहिनी। नमस्कारः। नमस्कारः। नमो नमः। This one then again? Okay. सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधामतिर्मेधा श्रुतिस्मृतिरनुत्तमा। उत्तमं भगिनी, धन्यवादाः। धन्यवादः। धन्यवादाः। अनघा। राम राम राम। राम राम राम। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका। धन्यवादाः अनघा। धन्यवादाः। राम राम राम। राम राम। जानकी राजाराम। नमस्ते भगिनि। नमस्ते भगिनी। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका। धन्यवादाः भगिनी। धन्यवादः। नमस्ते भगिनि। नमस्ते भगिनी। ash1614@yahoo.com. विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। Mahodaya, in the first pada, it is Vimarsha Rupini. Could you please chant that once? विमर्शरूपिणी And Vidya in the and Mahodaya, in the third pada, it is Sarvavyadhi Prashamani. So the dha will be Mahaprana. Could you please chant that once? सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। So Mahodaya, in Sarvavyadhi, so there is stress Sarvavyadhi Prashamani. Okay. सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। धन्यवादाः महोदय। Thank you. Ashalata भगिनी। अग्रगण्यचिन्तरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता। So Bhagini, in the first pada, it will be Agraganya Chintya Rupa. Will you please learn that once? अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। धन्यवादः भगिनी। धन्यवादः। शालिनी भगिनी। नमस्ते। नमस्ते भगिनी। ताम्बूलपूरितमुखी दाडिमिकुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानि मित्ररूपिणी। So Bhagini, in the third pada, it is Mridani Mitra Rupini. There is Dirgha over there. Okay, Mridani मित्ररूपिणी। धन्यवादः भगिनी। Thank you. नित्यतृप्ता। भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। धन्यवादाः भगिनी। Thank you Trayee. B Nandini भगिनी। पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसा मत्ता मातृकावर्णरूपिणी। धन्यवादाः भगिनी। स्वाति भगिनी। महाकैलासनिलया मृणालमृदौर्लता महनीया दयामूर्ति महासाम्राज्यशालिनी। नमस्कारः। So Bhagini, in the second pada, it is Mrinala Mridu Dorlata. Could you please chant that once? Okay. मृणालमृदुदौर्लता। It is Dorlata. मृणालमृदुदौर्लता। It is दोर्लता। Dorlata. Okay. मृणालमृदुदौर्लता। Aam Bhagini. Thank you. अस्तु भगिनी, धन्यवादाः। सन्ध्या MR भगिनी। आत्मविद्या आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। धन्यवादाः भगिनी। राम राम। राम राम राम। भावना ठाकुर भगिनी। जय श्री राम दीदी। जय श्री राम भगिनी। You please chant. कटाक्ष किङ्करीभूत कमलाकोटिसेविता क्षीरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुप्रभा। Bhagini, in the third pada, it is Shirasthita. क्षीरस्थिता। आं भगिनी, धन्यवादाः भगिनी। जय श्री राम दीदी। राम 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 भगिनी। मीनाक्षी भगिनी। राम राम राम। राम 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 भगिनी। हृदयस्थारविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। धन्यवादाः भगिनी। Thank you ma'am. तु साहा भगिनी। दरा दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। हाँ भगिनी, in the third pada it is Gunanidhi, so it is hrasva only. Gurumurtir Gunanidhir Gomata. Will you please chant that once? गुरुमूर्तिर्गुणनिधिर् गोमाता। Bhagini, there's no dirgha in dhi. It is dhi, so it is only hrasva. Okay. Sorry, I made a mistake again. No problem. Shall I chant again? Yes, Bhagini. गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। धन्यवादाः भगिनी। धन्यवादः भगिनी। सोलै भगिनी। नमस्ते। नमस्ते। देवेशी दण्डनीतिस्था। दहरागाशरूपिणी प्रतिपन्मुख्यराकान्त तिथिमण्डलपूजिता. So Bhagini, it is Dandanitistha and Mukhya and Tithi. So it is Mahapranas. Could you please chant the shloka once more? Okay. Deveshi दण्डनीतिस्था दहरागाशरूपिणी प्रतिपन्मुख्यराकान्ततिथि मण्डलपूजिता. Bhagini, Tha and Khya and Thi are Mahapranas. So could you chant that once more? The second line. Yes, Bhagini. प्रतिपन्मुख्यराकान्त तिथिमण्डलपूजिता. धन्यवादाः भगिनी. Thank you. Anupama Venu Madhav भगिनी. नमस्ते। कलात्मिका नमस्ते भगिनी. कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता. धन्यवादाः भगिनी. Thank you. Naveen Natarajan महोदय. नमस्ते। आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रह. धन्यवादाः महोदय. Thank you. Madhuri के भगिनी. माधुरी भगिनी. हरि ओम्. क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी. धन्यवादाः भगिनी. धन्यवादः. कृष्णप्रिया भगिनी. त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता. उत्तमं भगिनी, धन्यवादाः. सीतालक्ष्मी भगिनी. Namaskaram. नमस्कारः. राम राम. 127, right? Yes, भगिनी. विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिक्षेत्या ज्ञानदा ज्ञानविग्रहा. In the first line, Bhagini, it is Vagadhishwari. Could you stress on the Mahaprana and chant again? The entire verse or the only? No, just the word. Vagadhishwari. Uttamam, Bhagini. One more correction. When you're chanting this verse, Bhagini, don't take a split after Swarna Garbha and chant it as Varada. You chant this Swarna Garbha Varada together, okay? Okay. Issue you can chant. This is what you have to chant this together, though there are two names. Okay. Can I chant again? Vishwagarbha Swarnagarbha Varada Vagadhishwari Dhyanagамya Parikshetya Jnanada Jnanavigraha. Uttamam, Bhagini. धन्यवादाः. Thank you. Yuvraj महोदय. Please chant. सर्ववेदान्तसंवेद्य सत्यानन्दस्वरूपिणी लोपमुद्रार्चिता लीलक्लुप्तब्रह्माण्डमण्डल. It is Lopa Mudrarchita Leela Klipta Brahmanda Mandala. Can you repeat? Lopamudrarchita Leela Klipta Brahmanda Mandala. There is a dirgha after Lopa. Lopa Mudrarchita Leela Klipta Brahmanda Mandala. Lopamudrarchita Leela Yes, Klipta Brahmanda Mandala. उत्तमं महोदय, धन्यवादाः। विनोदवर्तिनी राजलक्ष्मी भगिनी, राम राम राम। Can you chant? अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगता योग्या योगानन्दा युगन्धरा। उत्तमं भगिनी, धन्यवादाः। धन्यवादः। धन्यवादः। अपर्णा शर्मा भगिनी। इच्छा शक्ति ज्ञान शक्ति क्रिया शक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। उत्तमं भगिनी, धन्यवादाः। धन्यवादाः। धरणी भगिनी। अष्टमूर्तिर्रजा जयत्री लोकयात्रा विदायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता। Bhagini, in the first line it is Lokayatra Vidhayini, and in the second line it is Ekakini Bhumarupa. Could you stress on the Mahapranas and chant again? Yes, ma'am. Ashtamurtirraja Jaitri Lokayatra Vidhayini Ekakini Bhumarupa Nirdvaita Dvaitavarjita. धन्यवादाः भगिनी, राम राम राम। धन्यवाद ma'am. धन्यवादाः। Gayatri Manjunath भगिनी। Namaskaram. Can you hear me? नमस्कारं भगिनी। Yes. Annada Vasudha वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। In the second line, Bhagini, it is Brihati Brahmani, not Brahmani. Can you chant again? Yeah. Brihati Brahmani Brahmi Brahmananda Balipriya. उत्तमं भगिनी, धन्यवादाः। धन्यवादः। धन्यवादाः। ज्योति सोमय्या भगिनी। क्षम्यताम्। भाषा रूपा बृहत्सेना भावा भाव विवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः। Bhagini, can you chant the second line again? सुखाराध्या शुभकरी शोभना सुलभा गतिः। उत्तमं भगिनी, धन्यवादाः। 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 अजिता। नमस्कार। नमस्कारं। राजराजेश्वरी राजायिनी राज्यवल्लभा राजत्कृपा राजपीठ निवेशित निजाश्रिता। भगिनी, can you help me? Ram Ram Ram. I can't hear properly. Can you chant again? Rajarajeshwari. राजदायिनी राजवल्लभा राजकृपा राजपीठ राजपीठनिवेशित निजाश्रिता. I'm not getting the last pada. Can you chant the last Rajatrupa Rajpeeth Niveshita Nijashrita. Jyoti Bhagini, can you please mute? Vishnu Bhagini? Ajita Bhagini. Can you chant the last pada again? Rajapitha? Yeah, I'm not getting that actually. I need to follow you. Can you help me? I can follow you. Sure. 1 second. Rajat Kripa Rajapitha Niveshita Nijashrita. Rajapitha Niveshita Nijashrita. Rajapitha. Ajita Bhagini, Yeah. please come. Rajat Kripa Rajapitha Niveshita Nijashrita. After Rajapitha, can you not give a pause and chant? Okay. Take a breath after Rajat Kripa. Yeah. Rajat Kripa Rajapitha Niveshita Nijashrita. Uttamam Bhagini. Dhanyavadaha. Dhanyavadaha. Nivedita Purohit Bhagini. नमस्कारं। राजेश्वरी राजदायिनी राज्यवल्लभा राजराजेश्वरी। Rajarajeshwari राज्यदायिनी राज्यवल्लभा राजत्कृपा राज्य। Ma'am, I'll just repeat after you. Can you? Sure. Rajarajeshwari राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठ निवेशित निजाश्रिता। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राज्यपीठा निवेशिता निजाश्रिता। Don't give a pause after Rajapitha, Bhagini. Can you chant again? Yeah. Rajatkripa. Yeah, sure. Rajatkripa Rajyapeetha Niveshita Nijashrita. Uttamam, Bhagini. Dhanyavadaha. Dhanyavadaha, Ishu. We can do the Mangalam. Sarva Mangala Mangalye Shive Sarvartha Sadhike Sharanye Tryambake Devi Narayani Namostute. Pranams to everyone. Dhanyavadaha. Punarmilamaha.